नमस्कार मित्राणि, अस्यां शृङ्खलायां भवतां समेषां भूय भूय सुस्वागतं। भवन्तः जानन्ति एव सीटेट् अर्थात् केन्द्रीय शिक्षक पात्रता परीक्षा डिसेम्बर् मासे आयोजिता भविष्यति। अतः शुभस्य शीघ्रमिति ध्येयवाक्यं मनसि निधाय भवन्तः अद्यारभ्य सीटेट् परीक्षा कृते अभ्यासरताः सज्जीकृताश्च भवन्तु। अयम् अस्माकं लघुप्रयासः वर्तते। वीडियो माध्यमेन भवन्तः उपकृताः भविष्यन्ति इति सुनिश्चितम्। अस्यां शृङ्खलायां गतवर्षस्य प्रश्नपत्र आधारीकृत्य कुल 50 प्रश्नाः विद्यन्ते। अतः साक्षात् प्रश्नपत्रम् अवलोकयामः। पश्यन्तु, अस्मिन् प्रश्नपत्रे प्रथमतः एकः अनुच्छेदः प्रदीयते। एनम् अनुच्छेदं भवन्तः पठित्वा उत्तरं करिष्यन्ति। किञ्चित् क्षणम् अपेक्षते। पश्यन्तु, एनम् अनुच्छेदं भवन्तः पठितुं शक्नुवन्ति। पश्यन्तु, अथ एकदा भगवान् बोधिसत्त्वः बहुजन्मार्जितपुण्यफलैः शिवीनां राजा बभूव। स बाल्यादेव वृद्धोपसेवी विनयशीलः शास्त्रपारङ्गतश्च आसीत्। जनकल्याणकर्मसु रतः असौ पुत्रवत् प्रजाः पालयति स्म। कारुण्य औदार्य सद्गुणोपेतः स नगरस्य समन्ततः धनधान्यसमृद्धाः दानशालाः अकारयत्। तत्र अर्थीनां समूहः अन्न पान वसन रजत सुवर्णादिकानि अभीष्टानि वस्तूनि प्राप्य सन्तुष्टः अभवत्। राज्ञः दानशीलताम् आकर्ण्य देशदेशान्तरेभ्योऽपि जनाः तं देशम् आयान्ति स्म। अथ कदाचित् दानशालासु विचरन् स राजा बहुधनलाभेन सन्तुष्टानाम् अर्थीनां विरलसङ्ख्यां विलोक्य अचिन्तयत्, मम अर्थिनः तु धनलाभमात्रेण सन्तोषं भजन्ते। नूनं ते दानवीराः सौभाग्यशालिनः यान् याचकाः शरीरस्य अङ्गानि अपि याचन्ते। एवं राज्ञः स्वेषु गोत्रेष्वपि निरासक्तिं विज्ञाय सकलं ब्रह्माण्डं व्याकुलं सञ्जातम्। इत्थं रूपेण अयम् अनुच्छेदः आसीत्। अतः अस्य अनन्तरं प्रश्नाः प्रदीयन्ते। परितः इति अर्थे अत्र किं पदं प्रयुक्तं? पश्यन्तु, अत्रैव उत्तरमस्ति। किम् उत्तरं भविष्यति? न नगरस्य समन्ततः। परितः इत्यस्य कृते समन्ततः पदम् अत्र प्रयुक्तं। पश्यन्तु, अतः प्रथमप्रश्नस्य उत्तरं भविष्यति समन्ततः अर्थात् परितः।
तदनन्तरं के दानवीराः सौभाग्यशालिनः आसन्। के आसन्? अस्य उत्तरं भविष्यति यैः सह प्रभूतं धनमस्ति। किं भविष्यति उत्तरम्? ऑप्शन 4 यैः सह प्रभूतं धनम् अस्ति। तदनन्तरं पश्यन्तु, राजा किं दृष्ट्वा चिन्ताशील अभवत्? राजा किं दृष्ट्वा चिन्ताशील अभवत्? अत्रैव उत्तरमस्ति किं दृष्ट्वा चिन्ताशील अभवत्? न विलास जनसमूहं दृष्ट्वा चिन्ताशील अभवत्। उत्तरं भविष्यति ऑप्शन 3 उत्तरम्। अनन्तरं जनाः अभीष्टानि वस्तूनि कुतः प्राप्नुवन्ति स्म? कुतः प्राप्नुवन्ति स्म? न अस्य उत्तरं भविष्यति सुवर्णापणतः। किं भविष्यति? सुवर्णापणतः, अर्थात् सुवर्णस्य यः आपणः आसीत् तस्मात् ते अभीष्टानि वस्तूनि प्राप्नुवन्ति स्म। ऑप्शन 1। अनन्तरं विज्ञाय पदे प्रत्ययः अस्ति। विज्ञाय पदे प्रत्ययः अस्ति, ल्यप् प्रत्ययः अस्ति। किम् अस्ति? ल्यप् प्रत्ययः। कथं भवति? न वि उपसर्गपूर्वक ज्ञा धातु इत्यस्मिन् ल्यप् प्रत्यय कृते सति यकार अवशिष्ट वा अवशेषः भवति। ततः वि उपसर्गपूर्वक ज्ञा धातौ ल्यप् प्रत्यय कृते सति विज्ञाय पद निष्पन्नं भवति। अतः अस्मिन् विज्ञाय पदे ल्यप् प्रत्यय अस्ति। अनन्तरम् अथ एकदा भगवान् डैश बभूव वाक्ये कर्तृपदम् अस्ति। अस्य उत्तरम् अस्ति, एकक्षणम् अपेक्ष्यते। अत्रैव उत्तरमस्ति, पश्यन्तु। अथ एकदा भगवान् बोधिसत्त्वः बहुजन्मार्जित पुण्यफलैः शिवीनां राजा बभूव। किं बभूव? राजा बभूव। तर्हि किं बभूव? न राजा बभूव। अतः अस्मिन् वाक्ये कर्तृपदमस्ति राजा। किम् अस्ति? राजा। अतः अस्य उत्तरं भविष्यति ऑप्शन 3 राजा। तदनन्तरं पेडागोगी सम्बन्धितः प्रश्नः। अर्थज्ञानद्वारा सम्प्रेषण क्षमता विकास इत्यनेन अभिप्राय अस्ति। इत्यनेन किम् अभिप्राय भवति? इत्यनेन व्याकरणात्मकी संरचना। अस्य उत्तरं भविष्यति ऑप्शन 1 व्याकरणात्मकी संरचना। अनन्तरं समुचित भाषा कौशल क्रम मन्यते। समुचित भाषा कौशल क्रम मन्यते किं? न श्रवणं, भाषणं, लेखनं, पठनं। ये भाषा पारंगताः सन्ति अथवा भाषायाः ये समर्थकाः सन्ति ते वदन्ति प्रथमे कश्चन बालकः प्रथमे शब्दं शृणोति, तदनन्तरं कथयति, तदनन्तरं लिखति, तदनन्तरं पठति। अनेन क्रमेण भाषायाः वृद्धिः भवति, अर्थात् भाषा वर्धते। अर्थात् सम्यक्तया बालकः अथवा शिशुः
भाषां जानति। अतः अस्य उत्तरं भविष्यति श्रवणं, भाषणं, लेखनं, पठनं च। अनन्तरं समुचितभाषाधिगमनं तदैव भवति यदा किं भवति न अस्य उत्तरं भविष्यति लक्ष्यभाषायाः ध्वन्यात्मकता स्वरूपं च मातृभाषानुगुणं भवतः। अतः उत्तरं किं भवति ऑप्शन 3 लक्ष्यभाषायाः ध्वन्यात्मकता स्वरूपं च मातृभाषानुगुणं भवतः। तदनन्तरं पश्यन्तु एकक्षणम् अपेक्षते। पश्यन्तु केचन छात्राः सूचीलिखित उत्तरेभ्यः शीर्षकसहितं समुचितम् उत्तरम् अन्वेष्टुं निर्दिष्टाः। पूर्वम् एव ते सामग्र्याः स्वरूपविषये किञ्चित् प्रष्टुम् इच्छन्ति। इदं किं भवति? इदं भवति प्रश्नोत्तरसन्दर्भे ऊहां कुर्वन्ति। किं कुर्वन्ति? न प्रश्नोत्तरसन्दर्भे ऊहां कुर्वन्ति, गेस् कुर्वन्ति। अस्य उत्तरं भविष्यति ऑप्शन 4। अनन्तरं छात्राः सहस्रं वक्तुम् इच्छन्ति, गतिविधिः अधिक उद्देश्यपूर्ण भवेत् इत्यर्थं किं समीचीनम्? किं समीचीनं भवति? न इत्यर्थं शब्दकोशं द्रष्टुं प्रेरणं समीचीनं भवति। अतः उत्तरं किं भविष्यति? न ऑप्शन 2। अनन्तरं मानवस्य विचाराणां प्रभावी सम्प्रेषणस्य लिखित मौखिकं रूपेण च मध्ये परस्परं सम्बन्धस्य आधारभूतम् अथवा प्रमुखं तत्त्वं किं? प्रमुखतत्त्वं किं भवति? प्रमुखतत्त्वं भवति बृहत् अक्षरीकरणं लेखनचिह्नाङ्कनं च। किं भवति? बृहत् अक्षरीकरणं लेखनचिह्नाङ्कनं च। ऑप्शन 3। तदनन्तरं अध्यापकः अध्यापिका उदाहरणैः सह व्याकरणात्मकसंरचनां पाठयितुं दृश्यश्रव्य उपकरणानां प्रयोगं करोति। छात्राः प्रभावीसम्प्रेषणार्थं लेखनेन, भाषणेन वा एतेषां पठिततत्त्वानां सम्यक् उपयोगं कुर्वन्ति। एषा प्रक्रिया अस्ति। एषा प्रक्रिया किं भवति? एषा प्रक्रिया भवति रचनात्मकी प्रक्रिया। किं भवति? रचनात्मकी प्रक्रिया। अनन्तरं छात्राणां लिखितकार्यसम्बन्धत्रुटिसंशोधनार्थं प्रभावी प्रक्रिया अस्ति। प्रभावी प्रक्रिया किं भवति? न अशुद्धीनां पुनः पुनः अवलोकनम्। ऑप्शन 4 करेक्ट आंसर। अनन्तरं छात्राः प्रायः सर्वत्र एव प्रथमभाषाम् अथवा तृतीयभाषाम् अवगन्तुं वक्तुं च काठिन्यम् अनुभवन्ति। छात्राणां साहाय्यार्थं कः समीचीन उपायः? छात्राणां साहाय्यार्थं समीचीन उपायः भवति प्रथमभाषासम्बन्ध अध्ययनभाषायाः शिक्षणं। क्षम्यतां, प्रथमभाषा सम्बन्ध अन्यभाषायाः शिक्षणम्। अस्य उत्तरं भवति ऑप्शन 1 प्रथमभाषासम्बन्ध अन्यभाषायाः शिक्षणम् इति समीचीनः उपायः भवति। अनन्तरं पश्यन्तु
वाचन प्रक्रियायां नूतन अपरिचित शब्दस्य अर्थं ज्ञातुं प्रथमं किं कर्तव्यं? प्रथमं सम्पूर्ण सन्दर्भं परिशील्य स्वयमेव अर्थं ज्ञातुं प्रयासः कर्तव्यः। ऑप्शन 1। अनन्तरम् उच्चस्तरीय पठन अवबोधन सन्दर्भे कानि तत्त्वानि प्रमुखानि भवन्ति? उत्तरं भविष्यति पाठ्यवस्तु सम्बन्ध प्रमुख शब्दानां छात्र भाषया पुनर्लेखनम्। अस्य उत्तरं भविष्यति ऑप्शन 4 पाठ्यवस्तु सम्बन्ध प्रमुख शब्दानां छात्र भाषया पुनर्लेखनम्। अनन्तरं लिखितानुच्छेदस्य आकलनार्थं प्रथमं सोपानमस्ति। किम् अस्ति प्रथमसोपानं भवति व्याकरणं। किं भवति व्याकरणम्। ऑप्शन 2 अस्य उत्तरं भविष्यति। अनन्तरं सन्दर्भ वैविध्य गतिविधि प्रयोग प्रतिपुष्टि इत्यादीनां दृष्ट्वा किम् अनुदेशनं छात्रेभ्यः अधिकान् अवसरान् ददाति? किं ददाति न दूरस्थं किं ददाति दूरस्थ अवसरान् प्रददाति। अनन्तरं सा द्विभाषी कक्षा लाभकारिणी भवति यत्र छात्राः स्वमूलभाषया लक्ष्यभाषया च परस्परं वार्तालापं कुर्वन्ति। कारणम् अस्ति किं कारणं भवति न पृथक् प्रयोजनार्थं सारण्यं भवति अवसराः च प्राप्यन्ते। ऑप्शन 4 करेक्ट आंसर। अनन्तरं पुनः एक अनुच्छेदः प्रदीयते। पश्यन्तु अनुच्छेदे किं कथितमस्ति। एकदा स्वाति नामक मुनि पिपासया पीडितो अभवत्। जलमूलम् अन्विष्यता तेन कश्चन आह्लादकर शब्दः श्रुतः। तम् अनुसृत्य स अग्रे गतः। तत्र कुत्रचित् पर्वतात् पतन्तः जलबिन्दवः शुष्कपन्नानाम् उपरि पतित्वा मधुरं सङ्गीतं जनयन्ति स्म। एतत् अवगत्य प्रेरितो सः तृषाकुलतां विस्मृत्य विज्ञान आश्रमम् आगतवान्। सङ्गीतसाधनेषु प्रतिध्वनेः उत्पादनार्थं यः सूक्ष्मक्रमः आवश्यकः तम् अन्विष्टवान्। सः एवं यत् सङ्गीतसाधनं निर्मितवान् तस्य नाम मृदङ्ग इति। किं भवति तस्य नाम मृदङ्ग इति। अनन्तरं एषा कथा भरतमुनेः नाट्यशास्त्रे वर्णिता। कुत्र वर्णिता? भरतमुनेः एषा कथा भरतमुनेः नाट्यशास्त्रे वर्णिता। अनन्तरं प्रतिध्वनिविज्ञानं विना सङ्गीतसाधनानां निर्माणम् असाध्यं वर्तते। न केवलं सङ्गीतशास्त्रे अपितु गणितशास्त्रे भौतिके रसायने जीवविज्ञाने आयुर्वेदे धनुर्वेदे भूविज्ञाने खगोलविज्ञाने नक्षत्रविज्ञाने धातुविज्ञाने रत्नविज्ञाने विमानविज्ञाने वास्तुविज्ञाने शिल्पविज्ञाने किं बहुना सैन्यविज्ञानेऽपि गभीर अध्ययनं कृत्वा अभूतपूर्वाः सिद्धयः सम्प्राप्ताः। महर्षि पराशर रचित वृक्षायुर्वेदे वृक्षाणां पर्णैः क्रियमाणाः विविधाः क्रिया वर्णिता। यथा प्रकाश निस्सारण प्रक्रिया अर्थात फोटोसिंथेसिस प्रोसेस, पर्णस्य
अवान्तरभागः पर्णकणेषु स्थितः प्लाज्मा बीजनिर्माणादयः रेखागणिते यः सिद्धान्तः पाइथागोरस् इति नाम्ना विख्यातः मूलतः स सिद्धान्तः बौधायनाचार्येण शूलसूत्रेषु पूर्वमेव निरूपितः। अनन्तरं प्रश्नः प्रदीयन्ते मधुर संगीत उत्पादनस्य कारणम् आसीत् किम् आसीत् आह्लादकर शब्दः किम् आसीत् आह्लादकर शब्दः आसीत् मधुर संगीत उत्पादनस्य कारणम् आसीत् ऑप्शन 4 करेक्ट आंसर। अनन्तरं मृदंग इति संगीत साधनस्य आविष्कारकः अस्ति कः आविष्कारकः अस्ति न महर्षि पराशरः। मृदंग इति संगीत साधनस्य आविष्कारकः अस्ति महर्षि पराशरः ऑप्शन 3 करेक्ट आंसर। अनन्तरं संगीत साधनानां निर्माणार्थम् अत्यावश्यकम् अस्ति किम् अस्ति अत्यावश्यकम् किमस्ति क्षमतां प्रतिध्वनिविज्ञानस्य ज्ञानं किमस्ति प्रतिध्वनिविज्ञानस्य ज्ञानं सङ्गीतसाधनानां निर्माणार्थम् अत्यावश्यकम् अस्ति। अनन्तरं बीजनिर्माणप्रक्रियासम्बन्धवर्णनं कुत्र अस्ति न वृक्षायुर्वेदे अस्ति कुत्र अस्ति बीजनिर्माणप्रक्रियासम्बन्धवर्णनं कुत्र प्राप्यते वृक्षायुर्वेदे प्राप्यते। अनन्तरं रेखागणित संबंध पाइथागोरस् इति सिद्धांत मूलतः दृश्यते कुत्र दृश्यते न शूलसूत्रेषु दृश्यते कुत्र दृश्यते शूलसूत्रेषु रेखागणित संबंध पाइथागोरस् इति सिद्धांत मूलतः दृश्यते। अनन्तरं न केवलं संगीतशास्त्रे गभीर अध्ययनं सिद्ध्यर्थं सम्प्राप्तः इति वाक्ये कर्मपदम् अस्ति इति वाक्ये कर्मपदं भवति किं गभीरं किमस्ति कर्मपदं गभीरम् अस्ति गभीरम् अस्य उत्तरं भवति ऑप्शन 1 गभीरम्। अनन्तरं यत् संगीतसाधनं निर्मितवान् वाक्ये निर्मितवान् क्रियापदस्य कर्तृपदम् अस्ति किं न मृदङ्गः किमस्ति कर्तृपदमस्ति मृदङ्गः। अनन्तरम् अत्र अभूतपूर्वः इति पदमस्ति किं पदमस्ति न सर्वनामपदं किमस्ति सर्वनामपदमस्ति अभूतपूर्वः। अनन्तरं जनयन्ति स्म इति क्रियाप्रयोगः अस्ति किमर्थं न भूतकालार्थे किमर्थं भूतकालार्थे भवन्तः जानन्ति स्म जोगे अतीतकालः अवबुध्यते अतः अत्रापि जनयन्ति स्म जनयन्ति इति लट् लकारे प्रयुक्तमस्ति परन्तु स्म योगे किं भवति न भूतकालम् अवबोधयति अतः अत्र जनयन्ति स्म इति क्रियाप्रयोगः अस्ति भूतकालार्थे। इत्थं रूपेण कुल 30 प्रश्नाः आसन्। यदि भवन्तः अस्माकं चैनल सब्सक्राइब न कृतवन्तः तर्हि यथाशीघ्रम् अस्माकं चैनल सब्सक्राइब कुर्वन्तु।